गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरु परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः अष्टादशः अध्यायः

हरीभक्ति सभाया हा वार्षिकोत सवे श्रीरामकृष्ण कलकत्तास्थ कलकत्ता स्थ हरीभक्ति प्रदायनी सभाम आगतवानस्ति अद्य अस्याः सभायाः सभाया हा वार्षिकोत श्रीकृष्णकृतलीलाविषयकीर्तनम् आरब्धम् श्रीकृष्णः चन्द्रावल्याः गृहं गतवान् इत्यतः श्रीमती इत्युक्ते राधा कथं कुपिता अभवत् इति विषयकं कीर्तनम् इदानीं प्रचलदस्ति राधायाः सख्यः तां समाश्वसितुं तां वदन्त्यः सन्ति श्रीमती कुतः कुपिता असि त्वं श्रीकृष्णस्य सुखं न इच्छसि केवलं स्वस्य सुखमेव इच्छसि इति भासते किल इति श्रीमती वदति सः चन्द्रावल्याः गृहं गतवान् इति मम कोपः न आगतः परन्तु सा सेवां कर्तुं न जानाति इति कोपः आगतः इति